इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सुनील जोशी। आदौ मुख्यवार्ताः। बिहारे विधानसभा निर्वाचनानां मतगणना वर्तते। महासंयुतेः अपेक्षया राष्ट्रिय लोकतान्त्रिक संयुतेः बहुमतस्य लक्षणं लक्ष्यते। 11 राज्याणाम् 58 विधानसभासनेषु संजातानाम् उपनिर्वाचनानाम् अपि मतगणना प्रवर्तते। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना शंघाई सहयोग संघटनस्य शिखरोपवेशनं दृश्यश्रव्यमाध्यमेन सम्बोधितम्। दक्षिणकश्मीरस्य शोपियां जनपदे सुरक्षाबलानाम् आतंकिनां च मध्ये संजात संघर्षे आतंकवादिनो व्यापादिताः। अपि च आईपीएल क्रिकेट क्रीडायां दिल्ली कैपिटल्स दलस्य निर्णायकः संघट्टः मुम्बई इंडियन्स दलेन साकम् अद्य सायं दुबई क्रीडांगणे भविष्यति। स्पर्धेयं सायं 7:30 प्रारप्स्यते। वार्ताः विस्तरेण। अद्य बिहार विधानसभा निर्वाचनानां मतगणना प्रवर्तते, यत्र वार्ताप्राप्तेः समयं यावत् प्रतिशतं 55% मतानां गणना संजाता इति सूच्यते। निर्वाचनायोगस्य अनुसारेण जनतादल यूनाइटेड दलेन आसनद्वयं पूर्णतः विजितमस्ति चेत् 42 आसनेषु बहुमतेन अग्रेसरद् अस्ति। 29 आसनेषु एनडीए इति राष्ट्रिय लोकतान्त्रिक संयुतिः अग्रगामिनी वर्तते चेत् तत्रैव 1 आसनेषु महासंयुतिः आसनद्वये बसपा दलम् अग्रेसरद् अस्ति। 4 आसनेषु एआईएमआईएम दलं बहुमतं प्रति सरद् अस्ति, अथ च आसनद्वये एलजेपी दलम् आसनत्रये च निर्दलीयाः सरन्ति अग्रे। प्रधानमन्त्री श्रीनरेन्द्रमोदी भारतपक्षतः ऐषमः शंघाई कॉपरेशन ऑर्गेनाइजेशन इति शंघाई सहयोग संघटनस्य शिखर सम्मेलने भागम् अभजत। भारत चीनयोर्मध्ये वास्तविक सीमरेखा विवादापीडस्य प्रभावः अस्मिन् उपवेशने स्पष्टम् एव दृग्गोचरितः। चीनदेशस्य राष्ट्रपतिः शी जिनपिंगश्चापि अस्मिन् उपवेशने उपातिष्ठत। एतदतिरिच्य पाकिस्तानम् अस्य प्रधानमन्त्री इमरान खानः अपि सम्मेलने उपस्थितः अवर्तत। प्रधानमन्त्रिणा मोदिना न हि निज सम्बोधनस्यारम्भे जिनपिंग इमरानयोः नाम गृहीतं, न च भाषणस्य अवसाने धन्यवादज्ञापनावसरे चीन पाकिस्तानयोः उल्लेखः कृतः। सम्पूर्णे समुपवेशने मोदिना जिनपिंगः पूर्णतः दृष्टिपथतः दूरे स्थापितः। मोदिनः भाषणावसरे जिनपिंग इमरानो अत्र तत्र दृष्टिपदं कुर्वाणो आस्ताम्। चीन पाकिस्तानयोः नामग्रहणं विनैव मोदिना प्रोदितं यत् केचन देशाः एससीओ संघटने द्विपक्षीय प्रकरणानाम् उत्थापनस्य प्रयत्नं कुर्वन्तः सन्ति। एतद्धि एससीओ संघटनस्य घोषणापत्रं विरुध्य वर्तते। प्रधानमन्त्रिणा प्रोदितं यत् अस्माभिः सर्वदा आतंकवादस्य, अवैध शस्त्रास्त्राणां तस्करणस्य, मादकपदार्थानाम् अवैध धनाहरणस्य च विरोधे आह्वानं कृतम् अस्ति। भारतं संघटनस्य घोषणापत्रे निर्धारितसिद्धान्तानाम् अनुसारेण तदनुरूपमेव कार्याचरणस्य निजप्रतिबद्धतायां सुदृढतया तिष्ठति। परन्तु एतत् दुर्भाग्यपूर्णमस्ति यत् संघटनस्य प्रस्तावे पौनःपुन्येन अनावश्यकतया द्विपक्षीय प्रकरणानां समावेशार्थं प्रयासाः विधीयन्ते, यद्धि घोषणापत्रस्य उल्लंघनम् अस्ति। एवंविधाः प्रयासाः एससीओ संघटनस्य परिभाषयित्रीं सर्वसम्मतिपूर्णं सहयोगभावनां विरुध्य वर्तते। प्रधानमन्त्री श्रीनरेन्द्रमोदी श्वः बुधवासरे वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्यमाध्यमेन ओडिशायाः कटकस्थे इनकम टैक्स अपीलिएट ट्रिब्यूनल इति आयकर अध्यर्थना अधिकरणस्य अत्याधुनिकस्य कार्यालयस्य आवासीय परिसरस्य उद्घाटनं करिष्यति। औद्घाटनिके कार्यक्रमे केन्द्रीयो विधिमन्त्री, शिलातैलमन्त्री, ओडिशायाः मुख्यमन्त्री, ओडिशा उच्चन्यायालयस्य मुख्यन्यायाधीशः, अन्ये न्यायाधीशाः, अन्ये गणमान्याः च सम्मिलिताः भविष्यन्ति। आयकर अध्यर्थना अधिकरणस्य कटकपीठस्य सृजनं 77-तमवर्षस्य मईमासस्य 23 कृतम् आसीत्, किञ्च 50 वर्षेभ्यः अधिकरणमिदं भाटकपरिसरे एव कार्यं करोति स्म। अस्य कटकपीठस्य अधिकारक्षेत्रे
सम्पूर्णम् अपि ओडिशा राज्यं परिगण्यते। प्रधानमन्त्री श्रीनरेन्द्रमोदी बृहस्पतिवासरे सायंकाले जवाहरलाल नेहरू विश्वविद्यालय परिसरे स्वामिनः विवेकानन्दस्य प्रतिमायाः अनावरणं दृश्यश्रव्यमाध्यमेन करिष्यति। जम्मूकश्मीरस्य शोपियां जनपदस्य कुठपोरा ग्रामे सुरक्षाबलैः सह संजाते संघर्षे द्वौ आतंकिनौ व्यापादितौ। भारते प्रति दशलक्षमितासु जनसंख्यासु मृत्युपरिमितिः 92मिता वर्तते। विश्वस्य सामान्य औसताख्या मृत्युपरिमितिः 60,100मिता वर्तते। विगतसप्ताहस्य परिमितिं पश्यामश्चेत् विश्वस्य परिमितिः दशलक्षमितेषु जनेषु 7 नूतनजनानां मृत्युः वर्तते स्म। तत्रैव भारते केवलं 3 नूतनानां मृत्युः इति प्रत्यपादयत् स्वास्थ्यमन्त्रालयस्य सचिवः राजेश भूषणः। एनजीटी इति राष्ट्रिय हरिताधिकरणेन राष्ट्रियराजधानीक्षेत्रे दिल्ल्यां नवम्बर मासस्य 30 यावत् अग्निक्रीडनकानां विक्रयणे प्रज्वालने च पूर्णतया प्रतिबन्धः श्रावितः। अधिकरणस्य अध्यक्षस्य आदर्श कुमार गोयलस्य आध्यक्ष्ययुतेन पीठेन उक्तं यत् एते प्रतिबन्धाः तेषु सर्वेषु क्षेत्रेषु प्रभावी भविष्यन्ति यत्र वायोः गुणवत्ता अत्यधिक निकृष्टतम्यां श्रेण्यां वर्तते। अधिकरणेन उक्तं यत् दीपावली, छठ इति सूर्यषष्ठी, क्रिसमस, नववर्ष आदि उत्सवानाम् अवधौ अग्निक्रीडनकानां प्रज्वालनस्य समयः होराद्वयं वर्तते। नेपालराष्ट्रस्य राष्ट्रपतिवर्यया विद्या देवी भण्डारी इत्यनया काठमाण्डुनगरे महात्मा गांधी विषये आयोजिते एकस्मिन् समारोहे गांधी के बारे में मेरी समझ इति गांधिनः विषये मम बोधः अस्य विषयोपरि एकं विशेषं संकलनं लोकार्पितम्। अवसरे अस्मिन् तत्रत्य भारतस्य राजदूतः विनय मोहन क्वात्रा चापि उपस्थितः आसीत्। भारतस्य दूतावासेन उक्तं यत् प्रशासन विभागेन आशास्यते यत् संकलनमिदं नेपालस्य युवजनान् महात्मा गांधिना साकं योजयिष्यति यस्य जीवनस्य आदर्शाः अधुनापि सकलविश्वाय समसामयिकाः, सार्वभौमिकाः, प्रासंगिकाश्च सन्ति। आईपीएल क्रिकेट क्रीडा स्पर्धानां निर्णायकद्वन्द्वे दुबय्याम् अद्य सायं दिल्ली कैपिटल्स दलस्य मुम्बई इंडियन्स दलस्य च मध्ये भविष्यति संघट्टः। दिल्ल्यां दलम् ऐदं प्राथम्येन आईपीएल क्रीडा स्पर्धा श्रृंखलायाः निर्णायकद्वन्द्वे सम्प्राप्तमस्ति। द्वितीय समर्हणीय द्वन्द्वे दिल्ली कैपिटल्स दलेन सनराइजर्स हैदराबाद दलं 17 धावनांकैः पराभूय निर्णायकद्वन्द्वे प्रविष्टम् अस्ति। अमेरिकीयेन राष्ट्रपतिना डोनाल्ड ट्रम्पेण रक्षामन्त्री मार्क एस्पेन्सर इत्यसौ अपदस्थीकृतः। ट्विटर इति सामाजिक सञ्जाले असौ लिखितवान् यत् राष्ट्रियातंकवाद निरोधक केन्द्रस्य निदेशकः क्रिस्टोफर मिलरः सद्य एव त्वरितरीत्या कार्यवाहक रक्षामन्त्रिपदं निर्वक्ष्यति। राष्ट्रपतिना ट्रम्पेण स्वकीये ट्वीट सन्देशे उक्तं यत् क्रिस्टोफर मिलरः साधिष्टः सिद्धो भविष्यति। मार्क एस्पर इत्यस्मै तस्य सेवार्थं धन्यवादं प्रददता ट्रम्पेण प्रोदितं यत् तस्य सर्वाः सेवाः समाप्ताः कृताः सन्ति। ट्रम्पेण अमेरिकीय निर्वाचने अधुना यावत् नवनिर्वाचितस्य राष्ट्रपतेः जो बाइडेन इत्यस्य समक्षं स्वकीयः पराजयः न स्वीकृतः अस्ति, किञ्च निर्वाचनस्य अनुमानित परिणामान् विरुध्य न्यायालये गमनस्य वार्तापि कृतास्ति। जनवरी मासस्य 20 दिनांके जो बाइडेनस्य राष्ट्रपतिपदग्रहणात् पूर्वं डोनाल्ड ट्रम्पस्य पार्श्वे प्राशासनिक निर्णयानाम् अधिकारः वर्तते इति वार्ताः।